अस्य श्रीखड्गमाला महामन्त्रस्य उपस्थेन्द्रियाधिष्ठायी वरुणादित्य ऋषयः गायत्री छन्दः सात्विकाकार भट्टारिक पीठस्थित कामेश्वराङ्क निलया श्रीमहाकामेश्वरी श्रीललिता भट्टारिका देवता ऐं बीजम् क्लीं शक्तिः सौः कीलकम् श्रीललिता प्रसाद सिद्ध्यर्थे जपे विनियोगः। ध्यानम् आरक्ताभां त्रिनेत्राम् अरुणिमवसनां रक्तताटङ्करम्याम् हस्ताम्बोजैश्च पाशाङ्कुशमदनधनुः सायकैर्विस्फुरन्तीम् आपीनो तुङ्गवक्षोरुह विलुडत्ता।